आजही 24 तास एक पाऊल पुढे। अभी प्राचीन काले संस्कृत साहित्य रचना हा जाता हा। केचते साहित्य प्रकार हा कथयतु भवति। पुराणम इत्येव नाम यत् प्राचीनम तदेव सुंदर तथैव नवकाव्यम न वंदनीय इति। न अतः आधुनिक संस्कृत साहित्य रचना विषये कथयतु भवति। प्राचीनः सुवर्णमयः भारतदेशः न केवलं धनसंपन्नः परं ज्ञानसंपन्नः साहित्येन समृद्धः आसीत्। साहित्ये वेदवाङ्मयानन्तरं रामायणं महाभारतं उपजीव्यकाव्यद्वयं प्रसिद्धम्। महाकाव्येषु कालिदासरचितस्य रघुवंशस्य लोकप्रियता अद्यापि दृश्यते। गीतिकाव्येषु कालिदासस्य मेघदूतं नाम अमरप्रेमकाव्यम्। काव्येषु नाटकं रम्यम् इति सूक्तिम् अनुसृत्य अहं नाटकविषये अपि कथयितुम् उत्सुका। संस्कृतनाट्यसृष्टेः शिल्पकारः भासः। तस्य स्वप्नवासवदत्तं नाटकं नाम अमरप्रेम्णः कथा। कविकुलगुरु कालिदासस्य विश्वविख्याते अभिज्ञानशाकुन्तले कन्यायाः पतिगृहप्रेषणसमये कण्वमुनेः वियोगदुःखेन या दीनावस्था जाता ताम् अधुनापि कन्यायाः पिता अनुभवति। शूद्रकविरचितस्य मृच्छकटिकनाटकस्य नायकः चारुदत्तः तथा च नायिका वसन्तसेना मराठीनाटके तथैव उत्सव इति हिन्दीचित्रपटे अपि लोकप्रिया जाता। राजकारणम् अधिकृत्य रचितं विशाखादत्तस्य मुद्राराक्षसनाटकम्। रत्नावली नागानन्दादीनि बहूनि नाटकानि उपलब्धानि संस्कृतसाहित्ये। समाजे ये प्रश्नाः सन्ति, ये आधुनिकाः विषयाः सन्ति, तेषु विषयेषु किमपि चिन्तनम् अस्माभिः करणीयम् इति मत्वा मया 25 नाटकानि लिखितानि सन्ति। तथैव तत्र ये विषयाः सन्ति ते सर्वे विषयाः आधुनिकाः एव सन्ति। पुराणमित्येव नाम यत् प्राचीनं तदेव सुन्दरं तथैव नवं काव्यं न वन्दनीयम् इति न। सामाजिकविषयान् अनुसृत्य विविधभाषासु नाटिकाः रचिताः। तासां भाषान्तरं लीना रस्तोगी महोदयया कृतमस्ति। मुम्बैनगर्यां संस्कृतसेवाकार्यरतेन श्रीप्रभाकरभात्कण्डे महोदयेन पर्यावरणं रक्तदानं सैनिकानां विधवास्त्रीणां जीवनं बालकर्मचारिणः इति विविधविषयान् अनुसृत्य वृक्षरक्षणं महादानम् इति बहुविधानि नाटकानि विरचितानि। मराठीसाहित्ये तमाशा इति लोकप्रियं नाटकं वर्तते। सापि रचना तेन संस्कृते कृता या मुक्ता इति नाम्ना प्रसिद्धा अस्ति। संस्कृतभाषासंस्थायाः संस्कृतप्रसाराय विविधाः उपक्रमाः सन्ति। तेषु संस्कृतभाषायां गीतगायनकार्यक्रमाः आयोजिताः सन्ति। पश्यामः शृण्मः संस्कृते गायनम् इति झी तास वाहिन्यै वार्ताहरो हेमन्त बिर्जे मुम्बई। झी 24 तास एक पाऊल पुढे।